हरिः ओम्। श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा कृते। ईशानं जगदोष्य वेङ्कटपदे विष्णोर्परप्रेयसी त्वत्वक्षस्थलनित्यवासरसिकां दक्षान्दिशंवर्त्वितीं बद्मालङ्कृतपाणिपल्लवयुतां बद्मासनस्तां श्रियं वात्सल्यादिघ्नोज्ज्वलां भगवती वन्दे जगन्मातरम्। मानादितप्रदितविभवां मङ्गलं मङ्गलानां वक्षपीडं मदविजयिनो भूषयन्ति स्वकान्त्या प्रत्यक्षानुश्रविकमहिमप्रार्थनीनं प्रजानां श्रेयो मूर्तिं श्रियमशरणद्वां शरण्यां प्रपद्ये। आविर्भावकलशजलतात् वत्परे वापि यस्याः स्थानं यस्या सरसिजवनं विष्णुवक्षस्थलं वा भूमा यस्या भुवनमखिलं देवि दिव्यं पथं वा स्तोहप्रञ्जैरणवतिगुणा स्तूयसे कदत्वं स्तोतव्यत्वं दिशति भवति देहिभिः स्तूयमाना तामेव त्वामनितरगतिः स्तोतुमाशंसमानाः। सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं सेवोपेक्षाद्धवचरणयो श्रेयसे कस्य न स्यात्।